षट्सप्ततितमः सर्गः। कम्पनादिवतः प्रवृत्ते संकुले तस्मिन् घोरे वीरजनक्षये अङ्गदः कम्पनं वीरमाससादरणोत्सुकः आहूय सोऽङ्गदं कोपात्ताडयामास वेगितः गदया कम्पनः पूर्वं स चचालभृशातः ससंज्ञां प्राप्य तेजस्वी चिक्षेप शिखरङ्गिरेः अर्दितश्च प्रहारेण कम्पनः पतितो भवे ततस्तु कम्पनं दृष्ट्वा शोणिताक्षो हतमृणे रथेनाभ्यपतत्क्षिप्रं तत्राङ्गदमभीतवत् सोऽङ्गदं निशितैर्बाणैस्तदा व्यव्याधिवेगितः शरीरधारणस्तीक्ष्णैः कालाग्निसमविग्रहैः क्षूरक्षूरप्रैर्नाराचैर्वत्सदन्तैः शल्यमुखैः कर्णिशल्यविपाठैश्च बहुभिर्निशितैः शरैः अङ्गदः प्रतिविद्धाङ्गो वालिपुत्रः प्रतापवान् धनुरग्र्यं रथं बाणान् ममर्द तरसा बली शोणिताक्षस्ततः क्षिप्रमसिचर्म समाददे उत्पपात दिवं क्रुद्धो वेगवान्निविचारयन् तं क्षिप्रतरमाप्लुत्य परामर्श्याङ्गदो बलिकरेण तस्य तं खड्गं समाच्छिद्य ननाद च तस्यां सफलके खड्गं निजगान ततोऽङ्गदः यज्ञोपवीतवच्छैनं चिच्छेद कविकुञ्जरः तं प्रगृह्य महाखड्गं विनद्य च पुनः पुनः वालिपुत्रोऽभिदुद्राव रणशीर्षे परानरीन् आयसीन्तु गदां वीरः प्रगृह्य कनकाङ्गदः शोणिताक्षः समाविध्य तमेवानुपपातः प्रजसंहितो वीरो यूपाक्षस्तु ततो बले रथेनाभियो क्रुद्धो वालिपुत्रं महाबलं तयोर्मध्ये कविश्रेष्ठः शोणिताक्षप्रजङ्खयोः विशाखयोर्मध्यगतः पूर्णचन्द्र इवाभवत् अङ्गदं परिरक्षन्तौ मैन्दो द्विविध एव च तस्य तस्थातुरभ्याशय परस्परदिदृक्षया अभिपेतुर्महाकायाः प्रतियत्ता महाबलाः राक्षसा वानरान् रोषा दासी चर्मगदाधराः त्रयाणां वानरेन्द्राणां स्त्रीभिः राक्षसपुङ्गवैः संसक्तानां महद्युद्धमभवद्रोमहर्षणं तेतुर्वृक्षान् समादाय सम्प्रचिक्षिपुराहवे खड्गेन प्रतिचिच्छेद तान् प्रजङ्घो महाबलः रथानश्वान् द्रुमैः शैलैस्ते प्रचिक्षुपुराहवे शरौगैः प्रतिचिच्छेद तान् यूपाक्षो निशाचरः सृष्टान् द्विविधमैन्दाभ्याद्रुमानुत्पाटिवीर्यवान् बाभञ्ज कथया मध्ये शोणिताक्षः प्रतापवान् उद्यम्य विपुलं खड्गं परमर्म निकृन्तनं प्रजङ्घो वालिपुत्राय अभिदुद्राववेगितः तमभ्याशगतं दृष्ट्वा वानरेन्द्रो महाबलः अजघानाश्वकर्णेन द्रुमेणातिबलस्तदा बाहुञ्चास्य स निस्त्रिंशमाजघान च मुष्टिना वालिपुत्रस्य घातेन सपपात क्षितावसि तन्दृष्ट्वा पतितं भौमौ खड्गमुत्पलसन्निभं मुष्टिं संवर्तयामास वज्रकल्पं महाबलः ललाटे स महावीर्यमङ्गदं मानरषभं माजघान महातेजाः स मुहूर्तं चचालः ससंज्ञां प्राप्य तेजस्वी वालिपुत्रः प्रतापवान् प्रजङ्घस्य शिरः कायात् खड्गेनापातयत् क्षितौ स यूपाक्षोऽश्रुपूर्णाक्षः पितृव्यनिहतेरणे अवरुह्य रथात् क्षिप्रं क्षणेषु खड्गमादते तमापतन्तं सम्प्रेक्ष्य यूपाक्षं द्विविधस्त्वरन् अजघानोरसिक्रुद्धो जग्राह च बलाद्बली गृहीतं भ्रातरं दृष्ट्वा शोणिताक्षो महाबलः आजघानगदाग्रेण वक्षसि द्विविदन्ततः स गदाभिहतस्तेन चचाल च महाबलः उद्यताञ्च पुनस्तस्य जहार द्विविधो गदामेतस्मिन्नन्तरो वीरो मैन्दो वानरयूथपः यूपाक्षं ताडयामास तलेनो रसवीर्यवान् तौ शोणिताक्षयूपाक्षौ प्लवङ्गाभ्यां तरस्विनौ चक्रदुः समरे तीव्रमाकर्षोत्पाटनं भृशं द्विविधः शोणिताक्षन्तो विदधार नखैर्मुखे निष्ठ्वे च वेगेन क्षेतावाविध्यवीर्यवान् यूपाक्षमपि संक्रुद्धो मैन्दो वानरयूथपः पीडयामास बाहुभ्यां स पपात हतक्षितौ हतप्रवीराव्यथिता राक्षसेन्द्र चमुस्तदा जगामभिमुखी सा तु कुम्भकर्णसुतो यतः आपतन्तीं स वेगेन कुम्भस्तां सान्त्वयच्छमो माथोत्कृष्टं महावीर्यैर्लब्धलक्षैः प्लवङ्गमैः नीपातितमहावीरान् दृष्ट्वा रक्षजमों ततः कुम्भप्रचक्रे तेजस्वी रणे कर्मसु दुष्करं स धनुर्धन्विनां श्रेष्ठः प्रगृह्य सुसमाहितः मोमो चाशी विषप्रख्यान् शरान् देहविदारणान् तस्य तच्छुशुभे भूयः सशरं धनुरुत्तमं विद्युदैरावर्चिताषद्भिर्द्वितीयेन्द्रधनुर्यथा आकर्णाकृष्टमुक्तेन जघान द्विविदन्तदा तेन हाटकपुङ्खेन पत्रिणा पत्रवाससा सहसाभिहतस्तेन विप्रमुक्तपदस्फुरन् नीपपाताद्रिकूटाभविक्फलः प्लवगोत्तमः मैन्दस्थो भ्रातरं दृष्ट्वा भग्नं तत्र महाहवे भविदुद्राववेगेन प्रगृह्य महतीं शिलां तां शिलां तु प्रतिक्षेप राक्षसाय महाबलः बिभेद तां शिलां कुम्भः
प्रसन्नैः पञ्चभिः शरैः सन्धाय चान्यं सुमुखं शरमाशी विशोपमम् आजघान महातेजा वक्षसि द्विविजाग्रजं स तु तेन प्रहारेण मैन्दो वानरयूथपः मर्माण्यभिहतस्तेन पपात भुवि मूर्छितः अंगदो मातलो दृष्ट्वा पतितौ तु महाबलो अभिदुद्राववेगेन कुम्भमुद्यतकार्मुकं तमापतन्तं विव्याधः कुम्भः पञ्चभिरायुषैः त्रिभिश्चान्यैः शितैर्बाणैर्मातङ्गमिव तोमरैः सोऽङ्गदं विविधैर्बाणैः कुम्भो विव्याधवीर्यवानाकुण्ठधारैर्निशितैस्तीक्ष्णैः कनकभूषणैः अङ्गदः प्रतिविद्धाङ्गो वालिपुत्रो न कम्पते शिलापादपवर्षाणि तस्य मूर्ध्नि ववर्षः स प्रचिच्छेद तान् सर्वान् बिभेद च पुनः शिलाः कुम्भकर्णात्मज श्रीमान् वालिपुत्रसमीरितान् नापदन्तं च सम्प्रेक्ष्य कुम्भो वानरयूथपं भ्रवोर्विव्याध बाणाभ्यामुल्काभ्यामिव कुञ्जरं तस्य शुश्रावरुधिरं पिहिते चास्य लोचने अङ्गदः पाणिना नेत्रे पिधाय रुधिरोक्षिते सालमासन्नमेकेन परिजग्राह पाणिना सम्पीड्य चोरसिस्कन्धं करेणाभिनिवेश्य च किञ्चिदभ्यवानम्यैनमुन्ममाथ यथा गजः तमिन्द्रकेतुप्रतिमं वृक्षं मन्दरसन्निभं समुत्सृजन्तं वेगेन पश्यतां सर्वरक्षसां स बिभेदशितैर्बाणैः सप्तभिः कायभेदनैः अङ्गदो विव्यथे भीक्ष्णं ननाद च ममाह च अङ्गदं व्यथितं दृष्ट्वा सीदन्तमिव सागरे दुरासदं मरिश्रेष्ठं रामायान्ये निवेदयन् रामस्तु व्यथितं श्रुत्वा वालिपुत्रं मृणाजिरे व्याददे च हरिश्रेष्ठाञ्जाम्बवत्प्रमुखांस्ततः ते तु वानरशार्दूलाः श्रुत्वा रामस्य शासनम् अभिवेतुः सुसंक्रुद्धाः कुम्भमुद्यतकार्मुकं ततो द्रुमशिलाहस्ताः कोपसंरक्तलोचनाः रिरक्षितं तोऽभवत् अङ्गदं वानरषभाः जाम्बवांश्च सुषेणश्च वेगदश्रीजवानरः कुम्भकर्णात्मजं वीरं क्रुद्धाः समभितुत्रभो समीक्ष्य पततंस्तांस्तो वानरेन्द्रान् महाबलान् अववार शरोखेन नगेनेव जलाशयं तस्य बाणपथं प्राप्य न शेकुरातिवर्तितुं वानरेन्द्रा महात्मानो वेलामिव मोदधिः तांस दृष्ट्वा हरिगणान् शरवर्ष्टेभिर्दार्तितान् अङ्गदं पृष्ठतः कृत्वा भ्रातजं प्लवकेश्वरः अभिदुद्राववेगेन सुग्रीवः कुम्भमाहवे शैलासानुचरं नागं वेगवानिव केसरी उत्पाट्य च महाशैलान् अश्वकर्णान् धवान् बहून् अन्यांश्च विविधान् वृक्षान् चिक्षेप च महाबलः तां छादयन्तीमाकाशं वृक्षविष्ठिं दुरासदं कुम्भकर्णात्मज शीघ्रं चिच्छेद निशितैश्वरैः अभिलक्षेण तीव्रेण कुम्भेन निशितैश्वरैः अचितास्ते दुर्मार्यजुर्यथा घोरा शतघ्नयः द्रुमवर्षन्तु तच्छिन्नं दृष्ट्वा कुम्भेन वीर्यवान् वानराधिपतिश्रीमान् महासत्त्वो न विव्यथे निर्भिद्यमानः सहसा सहमानश्च तान् शरान् कुम्भस्य धनुराक्षिप्य बाभञ्जेन्द्रधनुष्प्रभम् अवप्लोत्य ततः शीघ्रं कृत्वा कर्मसु दुष्करम् अब्रवीत् कुपितः कुम्भं भग्नशृङ्गमिव द्वीपं निकुम्भाग्रजवीर्यन्ते बाणवेगवदद्भुतं सन्नतिश्च प्रभावश्च तव वा रावणस्य वा प्रह्लादबलिवृत्रघ्न कुबेरवर्णोपमा एकस्त्वमनुजातोऽसि पितरं बलवृत्ततः तामेवैकं महाबाहुं चापहस्तमरिन्दमं त्रिदशानातिवर्तन्ते जितेन्द्रियमिवाथयः विक्रमस्व महाबुद्धय कर्माणि मम पश्यतः वरदानात् पितृव्यस्ते सहते देवदानवान् कुम्भकर्णस्तु वीर्येण सहते च सुरासुरान् धनुषीन्द्रजितस्तुल्य प्रतापे रावणस्य च त्वमद्य राक्षसां लोके श्रेष्ठोऽसि बलवीर्यतः महाविमर्दं समरे मया सह तवाद्भुतम् अद्य भूतानि पश्यन्तु शक्रशं बरयोरिव कृतमप्रतिमं कर्म दर्शितं चास्त्रकौशलं पातिता हरवीराश्च त्वया वै भीमविक्रमाः उपालम्भभयाच्छापि नासिवीरमया हतः कृतकर्मपरिश्रान्तो विश्रान्तपश्य बलं तेन सुग्रीववाक्येन सावमानेन मानितः अग्नेराज्याहुतस्यैव तेजस्तस्याभ्यवर्धत तातः कुम्भस्तु सुग्रीवं बाहुभ्यां जगृहे तदा गजा विवाहितमदौ निश्वसन्तो मुहुर्मुहुः अन्योन्यगात्रग्रथितौ कर्षन्तावीतरेतरं विधूमां मुखतोज्ज्वालान् विसृजन्तो परिश्रमान् तयोः पादाभिघाताच्च निमग्ना चाभवन्मही व्याघूर्णिततरङ्गाश्च चुक्षुभे वरुणालयः ततः कुम्भं समुत्क्षिप्य सुग्रीवो लवणाम्भसि पातयामास वेगेन दर्शयन्नुदधे स्थलं ततः कुम्भनिपातेन जलराशिः समुत्थितः विन्ध्यमन्दरसङ्काशोऽभिसर्प समन्ततः ततः कुम्भः समुत्पत्य सुग्रीवमभिपत्य च अजघानोरसिक्रुद्धो वज्रवेगेन मुष्टिना तस्य वर्म च स्फोट बहुसुस्रावशोणितं स च मुष्टिर्महावेगः प्रतिजघ्नेऽस्थिमण्डले तथा वेगेन तत्रासीत्तेजः प्रज्वलितं मुहुः वज्रनिष्पेषसञ्जाता ज्वालामेरौ यथा गिरौ स तत्राभिहतस्तेन सुग्रीवो वानरषभः मुष्टिं सम्वर्तयामास वज्रकल्पं महाबलः
आर्चे सहस्रविकचं रविमण्डलसप्रभं समुष्टिं पातयामास कुम्भस्योरसि वीर्यवान् स तु तेन प्रहारेण विह्वलो भृशताडितः निपपात तदा कुम्भो गतार्थिरिव पावकः मुष्टिना बिहतस्तेन निपपाताशु रक्षसः लोहितांग इवाकाशाद्दीप्तरश्मिर्यदृच्छया कुम्भस्यापततो रूपं भक्तस्योरसि मुष्टिना बाभो रुद्राभिपन्नस्य यथा रूपं गवाम्पतेः तस्मिन् हते भीमपराक्रमेण प्लवङ्गमाना वृषभेण युद्धे महिषशैला सावनाचचाला भयञ्च रक्षांस्यधिकमिवेश इत्यार्षे श्रीमद्रामायणे वाल्मीकियादिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे कम्पनानिवधो नाम षट्सप्ततितमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।